ॐ श्री सुब्रह्मण्येश्वरस्वामिने नमः नारदादिदेवयोगि बृन्दवृन्निकेतनम् बर्हिवर्यवाहमिन्दुशीकरिष्टनन्दनम् भक्तलोकरोगदुःखपापसङ्घभञ्जनम् भावयामि सिन्धुतीरवासिनं षडाननम् तारकारिमिन्द्रमुख्यदेव वृन्दवन्दितं चन्द्रचन्दनादिशीतलङ्कमात्मभावितम् यक्षकिन्नरादिमुख्यदिव्यपूजितं भावयामि सिन्धुतीरवासिनं षडाननम् चम्पकाब्जमालतिसुमादिमाल्यभूषितम् दिव्यषट् किरीटहारकुण्डलाद्यलङ्कृतम् कुङ्कुमादियुक्तदिव्यगन्धपङ्कलिपितं भावयामि सिन्धुतीरवासिनं षडाननम् आश्रिता किलिष्टलोकरक्षणामराङ्ग्रिपम् शक्तिपाणिमच्युतेन्द्रपद्मसम्भवादिपम् शिष्टलोकचिन्तिता दसिद्धिदानलोलुपम् भावयामि सिन्धुतीरवासिनं षडाननम् वीरबाहुपूर्वकोटिवीरसङ्गसौख्यदम् शूरपद्ममुख्यलक्षकोटिशूरमुक्तिदम् इन्द्रपूर्वदेवसङ्गसिद्धनित्यसौख्यदम् भावयामि सिन्धुतीरवासिनं षडाननम् मनोरथाभिपूरकम् कुम्भसम्भवाय सर्वधर्मसारदायकम् तम्भवाब्धिपोतमम्बिकेयमाशु सिद्धितं भावयामि सिन्धुतीरवासिनं षडाननम् चन्द्रबिम्बकोटितुल्यवक्त्र पङ्कजम् वर्णनीयसश्चरित्रमिष्टसिद्धिदायकम् स्वर्णवर्णगात्रमुग्रसिद्धलोकशिक्षकम् भावयामि सिन्धुतीरवासिनम् षडाननम् पूर्वजन्म सर्व पुण्यसिद्धिदम् सर्वशत्रु भावयामि भावयामिरवासिनं षडाननम् इति श्री शङ्करभगवतः कृतौ तिरुचेन्दुश्री षण्मुखस्तोत्रं सम्पूर्णम् ना वीडियो कनके लैक् चेण् షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ కి సపోర్ట్ చేయండి